आञ्जनेयकृतसीतारामस्तोत्रम्। अयोध्यापुरनेतारां मिथिलापुरनायिकां राघवानाम् अलङ्कारं वैदेहानाम् अलङ्क्रियां रक्षाणां कुलदीपं स नमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्यात्यं पुत्रीं जनकभूपते वसिष्ठानुमदासारं सदानन्दमदानुकां कौसल्यागर्भसम्भूतं वेदिगर्भबोधिकां स्वयं पुण्डरीकविशालाक्षं स्फुरतीन्दीव रेक्षणां चन्द्रकान्ताननां भोजं चन्द्रबिम्बोमाननां मत्तमादङ्गगमनं मत्तहंस वधूकदां सन्दनार्तरभुजामत्यं कुङ्कुमार्तरभुजस्थलीं सापालाङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसीं हासनासिनीं दिव्यस्रकवस्त्रभूषणाम् अनुक्षणं कटाक्षभ्याम् अन्यान्वेषणकाङ्क्षिणौ अन्योन्यस्कृतसागरौ त्रैलोक्यगृहत्तम्पदी इमौ युवां प्रणम्याहं भजाम्यत्य कृतार्थताम् अनेन स्तौति यः स्तुतुत्यं रामं सीतां स भक्तितः तस्य तौ तनुदां पुण्याः सम्पदः स कलार्थदाः। एवं श्रीरामचन्द्रस्य जानकस्यास विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सत्यो विमुक्तितं यः पठेत् प्रतारुद्धाय सर्वान् कामान् आप्नुयात्। श्री सीतारामस्तोत्रं सम्पूर्णम्। हनुमान् स्तोत्रं वामे करे वैरिभितं वहन्तं शैलम्बरे शृङ्गलहारिडङ्गं ददानमच्चच्छवि यज्ञसूत्रं भजे ज्वलत्कुण्डलम् आञ्जनेयं सपीतकौबीनमुतञ्जिताङ्गुलीं समुज्ज्वलन् मौजयजि नोपवीदिनं सकुण्डलं वंशिका समावृतं तमरञ्जनेयं चरणं प्रपद्ये।